श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। द्रव्यस्य उत्पत्ति क्षणे गुणः वा क्रिया वा नोत्पद्यते इति अन्ते निरूपितम्। कुतः तथा अङ्गीक्रियते अस्मिन् शास्त्रे इत्युक्ते कारणस्य कार्यपूर्वक्षणवृत्तित्वम् अङ्गीक्रियते। कारणं कार्योत्पत्तेः प्राक् तिष्ठति, एकं क्षणं वा प्राक् तिष्ठति इति नियमः अस्मिन् शास्त्रे वर्तते। तर्हि पश्यन्तु, गुणस्य समवायिकारणं द्रव्यं चेत् यत्र गुणाख्य कार्यम् उत्पद्यते तत्र तस्य समवायिकारणभूतं द्रव्यम् अवश्यं पूर्वस्मिन् क्षणे वर्तते इति अङ्गीकर्तव्यम्। अतः द्रव्यस्य कार्यपूर्ववृत्तित्व अङ्गीकरणाय कार्यशब्देन अत्र गुणः वा क्रिया वा द्वयोर्मध्ये अन्यतरत् पूर्वक्षणवृत्तित्वम् अङ्गीकर्तुं द्रव्यम् उत्पत्तिक्षणे निर्गुणं निष्क्रियं च तिष्ठति इति अङ्गीक्रियते। तत्र समवायिकारणं द्रव्यं भवति इति निरूपितम्। ततः परम् असमवायिकारणम् इति अन्यत् कारणं वर्तते। तत्र त्रिविध कारणानि निरूप्यन्ते: समवायिकारणम्, असमवायिकारणं, निमित्तकारणम् इति। अधुना असमवायिकारणनिरूपणं कर्तुम् आरभ्यते। अथ किमेतत् असमवायिकारणं नाम? उच्यते निरूपितं हि समवायिकारणम् यद्धि स्वस्मिन् तादात्म्यसम्बन्धेन स्थित्वा समवायसम्बन्धेन कार्यं जनयति। यथा कपालः स्वस्मिन् तादात्म्येन स्थित्वा घटं जनयति। पश्यन्तु, कपालेन घटः उत्पद्यते। कपालः कारणं, कार्यं घटः। कार्यं घटः चेत् कार्याधिकरणं कपालः। कार्याधिकरणे कपाले कार्यं घटः केन सम्बन्धेन भवितुमर्हति? समवायसम्बन्धेन भवितुमर्हति। तस्मिन्नेव कार्याधिकरणे कपाले कपालः केन सम्बन्धेन भवितुमर्हति? तादात्म्यसम्बन्धेन भवितुमर्हति। तदेव अत्र निरूपितं। यथा कपालः स्वस्मिन् इत्यस्य कार्याधिकरणे इत्यर्थः स्वीकर्तव्यः। स्वस्मिन् तादात्म्येन स्थित्वा घटं जनयति। अतः कपालः घटसमवायिकारणम्। तादृशे समवायिकारणे यत् समवायेन स्थित्वा समवायेन कार्यमुत्पादयति तत् असमवायिकारणं। सम्यक् द्रष्टव्यम्। पूर्वं समवायिकारणस्य लक्षणं किमिति निरूपितम् इत्युक्ते समवायसम्बन्धावच्छिन्न कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न कारणताश्रयत्वं समवायिकारणस्य लक्षणमिति निरूपितम्। अधुना असमवायि लक्षणं कीदृशमस्ति इति पश्यन्तु। कार्यतावच्छेदकसम्बन्धः स एव सम्बन्धः इत्युक्ते समवायः सम्बन्धः। परन्तु कारणतावच्छेदकः सम्बन्धः कः आसीत् पूर्वं? समवायिकारणनिरूपणे तादात्म्यसम्बन्धः। अधुना समवायः सम्बन्धः प्रविष्टः। उभयत्रापि कार्यतावच्छेदकसम्बन्धः अपि समवायः सम्बन्धः, कारणतावच्छेदकः सम्बन्धः अपि समवायसम्बन्धः एव।
तथा च समवायसम्बन्धावच्छिन्न कार्यता निरूपित समवायसम्बन्धावच्छिन्न कारणताश्रयत्वम् असमवायिकारणस्य लक्षणम्। उदाहरणं पश्यामश्चेत् सम्यक् अवगमः भवति। पश्यन्तु, तादृशे समवायिकारणे अर्थात् घटः कार्यं चेत् कार्याधिकरणं किं भवति? कपालः, स एव समवायिकारणं। तथा च समवायिकारणे अर्थात् कार्यस्य अधिकरणे यत् यः पदार्थः यत् कारणं समवायेन स्थित्वा समवायसम्बन्धेन एव कार्यमुत्पादयति तत् असमवायिकारणम्। उदाहरणं निरूप्यते, यथा कपालद्वय संयोगः घटं प्रति असमवायिकारणं भवति। पश्यन्तु, कपालद्वय संयोगेन एव घटः उत्पद्यते। अत्र एकः कपालः अन्यत्र एकः कपालः इति चिन्तयतु। वस्तुगत्या एवं रूपेण समानपरिमाणेन न भवति। कपालद्वयम् इत्युक्ते कथं भवति ज्ञायते वा? घटस्वरूपम् एवं भवति, अधस्तात् तत्र अवकाशः भवति, रन्ध्रमिव भवति। अनन्तरम् एतादृशः कश्चन कपालः भवति, तम् आदाय अधस्तात् लेप्यते। एवमेव अस्ति, परन्तु अवगमनार्थं वयम् एवं किञ्चित् चिन्तयामः। एवमस्ति इति चिन्तयतु, अयम् एकः कपालः, अयम् एकः कपालः इति चिन्तयतु। अस्माभिः तादृशवस्तुनिरूपणं कर्तुं न शक्यते, पूर्वं यादृशम् उक्तम्, अतः एवं स्वीक्रियताम्। अथवा एवर् सिल्वर् इत्यादि धातवः वर्तन्ते किल, तैः यत्र निर्माणं क्रियते तत्र एवमेव क्रियते। उभयोः पार्श्वे समानाकारक कपालद्वयं भवति, तयोः योजनं क्रियते, वेल्डिङ्ग् क्रियते, तत्र तथैव भवति। तदिति मनसि चिन्तयतु। अयम् एकः कपालः, अयम् एकः कपालः। द्वाभ्यां कपालाभ्यां कश्चन घटः उत्पद्यते। तत्र अस्मिन् पार्श्वे कश्चन कपालः वर्तते, अत्र कश्चन कपालः वर्तते, मध्ये व्यवधानं वर्तते इति चिन्तयतु। तदानीं घटः उत्पद्यते वा? नोत्पद्यते। तयोः संयोगः अपेक्षितः, योजितं सत् घटः उत्पद्यते। तर्हि संयोगः अपि घटं प्रति कारणं। कयोः संयोगः? कपालाभ्यां संयोगः, कपालयोः संयोगः, कपालयोः संयोगः, कपालयोः संयोगः अपेक्षितः। तर्हि संयोगः अपि घटं प्रति कारणं। कीदृशं कारणं? समवायिकारणं तु न भवति। कुतः? घटं प्रति समवायिकारणं द्रव्यमेव किल, सर्वत्र समवायिकारणं भवति। अतः कपालः एव समवायिकारणं। तर्हि अत्र निरूपितः यः संयोगः, कपालयोः संयोगः, सः कीदृशं कारणं भवितुमर्हति? असमवायिकारणं भवतु। अधुना असमवायिकारणं किमिति चिन्तितं, परन्तु सः संयोगः कुत्र वर्तते? कपालयोः वर्तते। सम्यक् उक्तम्। कपालयोः वर्तते इत्युक्तं केन सम्बन्धेन वर्तते? संयोगः इति कः पदार्थः? कीदृशः पदार्थः? द्रव्यं वा? गुणपदार्थः। गुणः। तर्हि गुणः संयोगः, गुणी कपालः, तयोर्मध्ये संयोगः सम्बन्धः भवति। तर्हि पश्यन्तु, संयोगः कपाले, कपाले इत्यस्य कः अभिप्रायः? कार्याधिकरणे कपाले। कुतः एवम् उच्यते? प्रकृतस्थले कपालः स्वीकृतः घटक समवायिकारणमिति, अतः क्लेशो नास्ति। सर्वत्र अस्माभिः अयं कार्यकारणभावप्रकारः निरूपणीयः चेत् कथं वक्तव्यं? कार्याधिकरणे इति वक्तव्यम्। एवम् उच्यते चेत् सर्वत्र योजयितुं शक्यते। अतः कार्याधिकरणे अर्थात् कपाले संयोगः समवायसम्बन्धेन तिष्ठति। कार्याधिकरणे
येन संबंधेन स्थित्वा कार्यं जनयति सः संबंधः कारणतावच्छेदक संबंधः। संयोगः कार्याधिकरणे कपाले स्थित्वा समवाय संबंधेन इत्यस्य अभिप्रायः कः? कपाले घटः केन संबंधेन तिष्ठति? उभयोः पश्यन्तु, सर्वत्र लोके कार्यत्वेन अभिमतस्य एवं कारणत्वेन अभिमतस्य च एकत्र सामानाधिकरण्यम् अपेक्षितम्। उभयोः मेलनम् अपेक्षितम्, अन्यथा कार्यं नोत्पद्यते। सम्यक् अस्ति। अयं तु विषयः अनुभवसिद्धः एव, सम्यक् अस्माभिः लोके द्रष्टुं शक्यते। अधुना घटः कार्यं, कारणत्वेन कः पदार्थः अधुना अभीप्सितः अस्माकं? कपालो संयोगः, कपालयोः संयोगः। तस्मिन् विषये वयं चिन्तयन्तः स्मः। तर्हि तयोः कपालसंयोग घटयोः कारणयोः एकत्र स्थितिः सामानाधिकरण्यम् अपेक्षितम्। तत् स्थलं किं भवेत्? यत् समवादिकारणं भवति तदेव भवति, तदेव कार्याधिकरणम् इत्युच्यते। तर्हि उभयोः कार्यस्य कारणस्य च कारणत्वेन अभिमतस्य संयोगस्य च एकत्र स्थितिः कार्याधिकरणे। तत्र कार्यं येन संबंधेन भवति सः संबंधः कार्यतावच्छेदक संबंधः। अधुना पश्यन्तु, कार्यं घटः केन संबंधेन कार्याधिकरणे अस्ति? समवाय संबंधेन। एवं कारणत्वेन अभिमतः कपालयोः संयोगः कपाले केन संबंधेन तिष्ठति? तदपि समवाय संबंधेन। अत एव अत्र कारणतावच्छेदकः संबन्धः अपि समवायः, कार्यतावच्छेदक संबन्धोऽपि समवायः एव। सम्यक् अस्ति वा? तर्हि पश्यन्तु, लक्षणं किम् उक्तम्? लक्षणम् एतावता नोक्तम्, अस्माभिः चिन्तितं। किमिति? समवाय संबंधावच्छिन्न कार्यता निरूपित समवाय संबंधावच्छिन्न कारणताश्रयत्वम्। कस्य लक्षणमिदम्? असमवायिकारणस्य लक्षणमिदम्। अत्रापि इदम् एकं लक्षणं वर्तते, अन्यदपि किञ्चित् लक्षणं वर्तते। क्वचित् कारणतावच्छेदक सम्बन्धः असमवायिकारणस्थले अन्यदपि अपेक्षितः वर्तते, तस्य निरूपणं ग्रन्थकारेण एव क्रियते इति अहं चिन्तये। तदानीं पश्यामः। अधुना एतावत् बुद्धौ स्थापनीयं। किमिति? समवाय संबंधावच्छिन्न कार्यता निरूपित तादात्म्य संबंधावच्छिन्न कारणताश्रयत्वम् इति लक्षणम् उक्तं चेत् तत् कस्य लक्षणं भवेत्? समवायिकारणस्य लक्षणं। समवाय संबंधावच्छिन्न कार्यता निरूपित समवाय संबंधावच्छिन्न कारणताश्रयत्वम् इति लक्षणम् उक्तं चेत् तत् असमवायिकारणस्य लक्षणम् इति एतावता ज्ञातव्यमस्ति। पश्यन्तु, यथा कपालद्वय संयोगः घटं प्रति असमवायिकारणं भवति, तस्य विवरणं क्रियते। संयोगः हि गुणः सः पूर्वोक्तरीत्या इत्युक्ते गुणगुणिनोः समवायः इति पूर्वोक्तरीत्या समवायेन द्रव्ये कपाले भवति। एवं दण्डचक्रादिकारण समवधाने अपि न कपालद्वय संयोगेन विना घटस्य उत्पत्तिः भवति। पश्यन्तु, अधुना अनया पंक्त्या किं निरूप्यते? संयोगः घटोत्पादनार्थम् आवश्यकः इति निरूप्यते। हृदस्ति, कपालः अपि अस्ति, भ्रमणार्थं सर्वं दण्डः यद्यद् अपेक्षितं कारणसामग्र्यां संयोगं विना अन्यत् सर्वमस्ति। घटः उत्पद्यते वा? नोत्पद्यते। तदेव निरूपयति। पश्यन्तु, एवं दण्डचक्रादि कारण समवधाने अपि न कपालद्वय संयोगेन विना घटस्य उत्पत्तिः भवति। अतः कपालद्वय संयोगः घटस्य जनको अपि भवति, कारणं भवति इत्यर्थः। एवं सः कपालरूप घट समवायिकारणे समवाय संबंधेन स्थित्वा
घटात्मकं घटरूपं कार्यं जनयति अतः कपालद्वय संयोगः घटस्य असमवायिकारणम् सम्यक् अवगमः जातः किल अत्रैव उदाहरणान्तरं प्रदर्शयति एवं तन्तुद्वय संयोगः अपि तन्तौ अर्थात् पटः कार्यं वस्त्रम् इति चिन्तयतु पटस्य कार्याधिकरणं कार्यं पटः चेत् कार्याधिकरणं किं भवति कार्यं पटः कुत्र जायते पटौ पटः एव कार्यं तन्तौ इति वक्तव्यं तन्तौ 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 तर्हि तन्तुः कार्य समवायिकारणं सम्यक् अस्ति कार्याधिकरणं तदेव अत्र उच्यते एवं तत्र कार्याधिकरणे तन्तौ तन्तुद्वय संयोगः समवायसम्बन्धेन भवति अतः तन्तुद्वय संयोगः कार्यं प्रति पटं प्रति असमवादिकारणं भवति एवं तन्तुद्वय संयोगः अपि तन्तौ कार्याधिकरणे समवायेन स्थित्वा तत्रैव समवायेन पटात्मकं कार्यं जनयति इति तन्तुद्वय संयोगः पट असमवायिकारणं यथा समवायिकारण निरूपण अवसरे कार्यतावच्छेदकः सम्बन्धः समवायसम्बन्धः तथैव इहापि समवायः एव कार्यतावच्छेदक सम्बन्धे वैलक्षण्यं किमपि न जातम् कारणाधिकरणे कपालद्वय संयोगाधिकरणे कपाले अर्थात् कपालद्वय संयोगः यत्र जायते तदेव कार्याधिकरणं कपालद्वय संयोगाधिकरणे घटस्य समवायेनैव उत्पद्यमानत्वात् कारणतावच्छेदक सम्बन्धस्तु समवायिकारणत्वे पूर्वं तादात्म्यं प्रवेशितम् इह भवति समवायः एव सम्बन्धः तथा च लक्षणमधुना उच्यते समवाय सम्बन्धावच्छिन्न कार्यता निरूपित समवाय सम्बन्धावच्छिन्न कारणताश्रयत्वम् असमवायिकारणत्वम् असमवायिकारणस्य तदेव तटस्थं लक्षणं निष्कृष्टं लक्षणम् इदमेव अस्ति इदमेव ग्रन्थकृता कार्येण एकस्मिन्नर्थे समवेतं सत् कारणम् असमवायिकारणम् इत्युक्तम् मूलग्रन्थे एवमस्ति किल कार्येण कारणेन वा सह एकस्मिन्नर्थे समवेतं सत् कार्यम् उत्पद्यते तत् असमवायिकारणम् इत्युक्तम् तत्र अस्माभिः किञ्चित् सावधानतया द्रष्टव्यमस्ति कार्येण कारणेन वा सह इति वर्तते सम्यक् अस्ति वा अधुना कार्येण इत्यस्य विवरणं कृतं तावदेव एतावता कारणेन इत्यस्य विवरणं न कृतं मया आदौ एव वक्तुम् आरब्धम् अत्र इतोपि लक्षणान्तरं किञ्चित् वर्तते इति तन्मनसि निधाय एव मया उक्तम् अत्र कस्य निरूपणं कृतं कार्येण सह एकस्मिन् अर्थे इति उक्तं क्वचित् कारणेन सह इति लक्षणं स्वीक्रियते चेत् तत्र कार्यतावच्छेदकः सम्बन्धः अन्यादृशः भवति भवतु तद् एतेनैव निरूप्यते इति कृत्वा अग्रे पश्यामः इदमेव ग्रन्थकृता कार्येन सह एकस्मिन् अर्थे समवेतं सत् कारणम् असमवायिकारणम् इत्युक्तम् कार्येन अर्थात् घटेन सह एकस्मिन् अर्थे समवेतं समवाय सम्बन्धेन विद्यमानं सत् कारणम् असमवायिकारणम् यद्यपि च मूले कार्येण कारणेन सह एकस्मिन् अर्थे इत्यादि लिखितं तथापि तत्रत्यः कार्येण सह एकस्मिन् अर्थे समवेतम् इति भागः प्रथम असमवायिकारण निरूपण उपयोगी वर्तते इति कृत्वा तस्य निरूपणं कृतं कारणेन इति अंशः
द्वितीयस्य असमवायिकारणस्य निरूपणाय वर्तते, तस्य आवश्यकता तत्र अस्ति। तत्तु यथावसरं निरूपयिष्यते, अग्रे निरूपयिष्यते। अतः तस्मिन् विषये विचारः अधुना मास्तु। एवं कश्चन अन्यः अपि पदार्थः निरूपणीयः अस्ति कार्यकारणभावस्थले इति बुद्धौ स्थापनीयम्। अधुना तावदेव। एवं द्रव्यगतम् एकत्वमपि समवायेन घटे स्थित्वा तत्र द्वित्वरूपं गुणमुत्पादयति इति तदपि द्वित्वस्य असमवायिकारणं भवति। पश्यन्तु, एकस्मिन् घटे इत्युक्ते तद् एकत्वं वर्तते इत्येव अर्थः। एकत्वं गुणः संख्या, सा संख्या अधुना कुत्र वर्तते? घटे अस्ति। केन सम्बन्धेन? समवायसम्बन्धेन। तत्र द्वित्वं त्रित्वम् इति या संख्या वर्तते तत्रापि कश्चन विचारः वर्तते। द्वित्वादिकं संख्या वा अथवा किम् अस्ति तत्र गुणस्य गुणोत्पादकत्वं नास्ति इति अस्मिन् शास्त्रे स्वीक्रियते किल। एकत्व संख्या यदि द्वित्वादि संख्याम् उत्पादयेत् तर्हि गुणेन गुणः उत्पन्नः इति भवेत्। अतः द्वित्वादिकम् अपेक्षा बुद्धि जन्यम् इति अग्रे विचारः वर्तते। परन्तु अस्माभिः अधुना एतावता इदम् अवगन्तव्यम् अस्मिन् काले किमस्ति इत्युक्ते संख्या घटे स्थित्वा द्वित्वादिकम् उत्पादयति। तद्द्वित्वादिकं संख्या वा अन्यः कश्चन पदार्थः वा इति अनन्तरं चिन्तयामः। द्वित्वादिकम् अधुना कुत्र स्थित्वा केन सम्बन्धेन स्थित्वा किं जनयति? एकत्व संख्या घटे स्थित्वा केन सम्बन्धेन? समवाय सम्बन्धेन स्थित्वा द्वित्वादिकं जनयति। अतः द्वित्वादिकं प्रति द्वित्वादि संख्यां प्रति समवायिकारणं किं भवति? घटः भवति। सर्वथा तदेव किल अस्ति। घट द्रव्यमेव समवायिकारणं। तत्र पश्यन्तु, कार्यं द्वित्वादिकं, तत् कार्यं घटे केन सम्बन्धेन तिष्ठति? समवायसम्बन्धेन। कार्याधिकरणे घटे घटः केन सम्बन्धेन तिष्ठति? तादात्म्यसम्बन्धेन तिष्ठति। तथा च तादात्म्यसम्बन्धावच्छिन्न कारणताश्रयत्वं घटे अस्ति इत्यतः द्वित्वादिकं प्रति घटः समवायिकारणम्। तत्र तस्मिन् कार्याधिकरणे घटे एकत्वं समवायसम्बन्धेन तिष्ठति। कुतः? संख्या गुणः। तथा च कार्याधिकरणे घटे एकत्वं समवायसम्बन्धेन स्थित्वा द्वित्वादिकं समवायसम्बन्धेन जनयति इत्यतः द्वित्वादिकं प्रति एकत्वम् असमवायिकारणं भवति। सम्यक् अवगतं वा? अधुना क्लेशः अस्ति वा? पङ्क्तिं पश्यन्तु। एवं द्रव्यगतम् एकत्वमपि समवायेन घटे स्थित्वा तत्र द्वित्वरूपं गुणम् उत्पादयति इति तदपि द्वित्वस्य असमवायिकारणं भवति। पश्यन्तु, एकत्वस्य द्वैविध्यम् इदञ्च द्वित्व असमवायिकारणीभूतम् एकत्वं द्विविधं भवति। कथं? जन्ये घटादौ विद्यमानम् अनित्यम्। अयमपि विषयः अस्माभिः पूर्वं पठितः। नित्यगतं नित्यम्, अनित्यगतम् अनित्यम् इति पठितं किल। तस्य विवरणं पश्यन्तु। परमाणुगतं यद् एकत्वं तद् नित्यं। कुतः? नित्याश्रयत्वात्। घटगतम् एकत्वं तु अनित्यं। कुतः? अनित्याश्रयत्वात्। तस्य विवरणं क्रियते। इदञ्च द्वित्व असमवायिकारणीभूतम् एकत्वं द्विविधं भवति। जन्ये घटादौ विद्यमानम् अनित्यम्। घटोत्पत्ति द्वितीयादि क्षणे रूपादि गुणैः सह उत्पद्यते। इदम् एकत्वं घटोत्पत्ति द्वितीय क्षणे उत्पद्यते। कुतः तथा अङ्गीकर्तव्यम्? अस्माभिः आदौ एव चिन्तितं। घटः एकत्वादि संख्यां प्रति कारणं वर्तते। कारणस्य पूर्ववृत्तित्वम् अपेक्षितम्। अतः प्रथमक्षणे घटोत्पत्तिः चेत् तदनन्तरं यदा कदापि एकत्वस्य उत्पत्तिः, यदा कदापि इति केवलम् उच्यते मुखात्, द्वितीयक्षणे एव उत्पद्यते।
घटोत्पत्ति द्वितीयादि क्षणे रूपादि गुणैः सह उत्पद्यते कालांतरभावि द्वित्वादिकं प्रति असमवायि कारणञ्च अन्यत्तु एकत्वम् अन्यत्तु इत्युक्ते नित्य एकत्वम् एतावता पंक्त्या अनित्य एकत्वस्य विवरणं कृतं कुतः घटगत एकत्वम् अनित्यम् अनित्याश्रयत्वात् इति निरूपितम् इतः परं नित्यम् एकत्वं कीदृशं भवति कुत्र भवति इति उच्यते अन्यत्तु एकत्वम् आकाशात्मा आकाश आत्मादि नित्यद्रव्यगतम् तस्य आश्रयस्य तस्य इत्युक्ते संख्याश्रयीभूतस्य पदार्थस्य आकाशादेः आश्रयस्य नित्यत्वात् तदेकत्वमपि तद्गत एकत्वमपि आकाशादिगत एकत्वमपि आत्मत्वजातिवत् नित्यम् आत्मत्वजातिः नित्या अस्ति कुतः आश्रयस्य नित्यत्वात् तद्वदेव भवति च तत् द्वौ आत्मानौ आकाशात्मानौ इत्यादि प्रतीति विषय द्वित्वं प्रति असमवादि कारणम् आत्मगतम् एकत्वं तद्गत द्वित्वादिकं प्रति कारणं भवति पश्यन्तु अस्मिन् शास्त्रे परमात्मा जीवात्मा इति भेदः वर्तते जीवात्मानः बहवः वर्तन्ते तत्र द्वौ जीवात्मानौ इति व्यवहारः क्रियते चेत् तत्र द्वित्वम् उत्पन्नम् इत्येव किल अर्थः तादृशद्वित्वं प्रति किं कारणं भवति एकत्वं कारणं भवति तर्हि तादृशस्थले एकत्वम् असमवादिकारणं जीवात्मगतद्वित्वादिकं प्रति असमवादिकारणं कुतः जीवात्मा तदानीं समवादिकारणं भवति असमवादिकारणं तु एकत्वादिकं भवतु आकाशविषये कथं द्वित्वम् उत्पद्यते कथञ्चिदपि नैव उत्पद्यते किल एकः एव किल आकाशः इति चेत् आत्माकाशे आकाशम् इति नपुंसकलिङ्गे प्रयोगः वर्तते आत्माकाशे इति व्यवहारः क्रियते आत्मा च आत्मा आकाशः इति उभयोः मेलनं कृत्वा तदानीं द्वित्वं सम्पाद्यते किल तादृशद्वित्वं कुत्र भवति पश्यन्तु द्वौ रामौ इति वक्तुं न शक्यते एकः एव रामः रामलक्ष्मणौ इति वक्तुं शक्यते किल तदानीं तत्र द्वित्वं यत् प्रतीतं वर्तते तादृशद्वित्वस्य आश्रयः कः रामः वा लक्ष्मणः वा उभावपि तद्वदेव यद्यपि आकाशौ इति वक्तुं न शक्यते आकाशात्मानौ इति उक्त्वा तत्र प्रतीयमानस्य द्वित्वस्य आश्रयः कः इति पृष्टे आकाशः अपि द्वित्वाश्रयः भवति एवम् आत्मा अपि भवति एवं वक्तुं शक्यते न वा तर्हि द्वित्वाश्रयत्वम् आकाशस्य अस्ति न वा एवं सम्पादयितुं शक्यते यद्यपि आकाशः अनेकः न भवति तथापि तथैव अत्र निरूप्यते पश्यन्तु भवति च तत् द्वौ आत्मानौ इति व्यवहारः एवं आकाश आत्मानौ इत्यादि प्रतीति विषय द्वित्वं प्रति असमवादि कारणम् उत्पद्यमानत्वादेव द्वित्वादीनां सिद्धम् अनित्यत्वम् उत्पद्यते किल एकत्वेन जायते किल अतएव पश्यन्तु एकत्वं द्विविधम् द्वित्वादिकम् एकविधमेव कुतः तथा उच्यते एकत्वं द्विविधम् इत्यस्य अभिप्रायः एकत्वं नित्यपदार्थाश्रितं चेत् तदेकत्वं नित्यम् अनित्यपदार्थाश्रितं चेत् अनित्यम् द्वित्वादिकं तु सर्वत्र अनित्यमेव इत्येव किल मूलपङ्क्तिः वर्तते तस्य अयमेव अभिप्रायः द्वित्वं तु जायते चेत् सः अवश्यम् अनित्यः भवति अत एव तदुक्तम् उत्पद्यमानत्वादेव द्वित्वादीनां सिद्धम् अनित्यत्वं तदेतत् सर्वम् अनुसन्धाय उक्तम् अन्नं भट्टैः एकत्वं नित्यम् अनित्यं च कथं नित्यगतं नित्यम् एकत्वम् अनित्यगतम् एकत्वम् अनित्यं द्वित्वादिकं तु सर्वत्र अनित्यमेव इति अत्र च नित्यपदेन
आकाशादयः ग्राह्याः आश्रयीभूताः नित्याः ये पदार्थाः आकाशादयः ते ग्राह्याः पृथिव्यादिचतुष्टयस्य परमाणवः अपि शक्याः ग्रहीतुम् अनित्याश्च घटादयः लक्षणनिरूपणं तु कालग्रन्थवत् आलोचनीयम् संख्यालक्षणे परिष्कारः संख्यायाः लक्षणमिदस्ति तस्य विवरणं क्रियते कालनिरूपणे अतीतादिव्यवहार इत्यादि रूपे अतीतत्वं प्रकारः इति चिन्तितम् अत्र एकत्वादिव्यवहार हेतुः इति लक्षणकरणात् एकत्वादिरूपा संख्या एव व्यवहारेण जायमाने ज्ञाने शब्द व्यवहारो नाम शब्दप्रयोगः ज्ञानजनक शब्दप्रयोगः तादृश शब्दप्रयोगेन जायमाने ज्ञाने प्रकारविधया भासते ग्राह्या तथा च यावत् एकत्व द्वित्वादिरूपां संख्यां न विद्मः तावत् अन्यं बोधयितुम् अयमेकः इमौ द्वौ इति शब्दप्रयोगं कर्तुं न शक्नुमः पश्यन्तु कश्चन बालकः शिशुः वर्तते सः संख्यां न जानाति तेन एवं वक्तुं पार्यते वा तत्र एकः मार्जारः अस्ति इति वक्तुं पार्यते वा कुतः सः संख्यां न जानाति तर्हि संख्या विषयक अर्थात् संख्या प्रकारक शाब्दबोधं जनयितुं व्यवहारं कर्तुं सः न प्रभवति कुतः संख्यां न जानाति अनन्तरं सः विद्यालयं गच्छति तत्र आचार्यैः पाठितः सन् सः संख्याम् अधुना जानाति अधुना किं वदिष्यति माता तत्र पश्यतु एकः मार्जारः वर्तते इति वदिष्यति कुतः अधुना वक्तुं सः शक्नोति इत्युक्ते सः अधुना संख्यां जानाति तर्हि संख्याप्रकारक शाब्दबोधं प्रति शाब्दबोधं प्रति इत्युक्ते ज्ञानजनकं प्रति संख्या अपेक्षिता ज्ञानजनक शब्दप्रयोगं प्रति संख्या अपेक्षिता पूर्वं यथा अस्माभिः कालविषये विचारः कृतः तद्वदेव अस्ति पश्यन्तु तथा च यावत् एकत्वद्वित्वादिरूपां संख्यां न विद्मः तावत् अन्यं बोधयितुम् अयमेकः इमौ द्वौ इति शब्दप्रयोगं कर्तुं न शक्नुमः ताञ्च संख्यां ज्ञात्वा यदा अयमेकः इति प्रयोगं कुर्मः तदा अपरस्य पुरुषस्य मातुः वा कस्यचित् तेन ज्ञानमुत्पद्यते तेन इत्युक्ते तादृश शब्दप्रयोगेन ज्ञानमुत्पद्यते अयम् एकः इति ज्ञानमुत्पद्यते इत्याकारकं ज्ञानमुत्पद्यते तत्र पुरोवर्ति घटादिः तस्मिन् ज्ञाने पश्यन्तु अयम् एकः इति ज्ञानं मम उत्पन्नम् इति चिन्तयतु मम ज्ञाने घटः विशेष्यं भवति तत्र प्रकारः कः भवति एकत्वसंख्या तदेव अत्र उच्यते तत्र पुरोवर्ति घटादिः विशेषविधया भासते एकत्वं द्वित्वं वा यादृशशब्दप्रयोगः कृतः तदनुसारेण द्वित्वं वा प्रकारविधया भासते सा च प्रकारता प्रकारतायाः अधिकरणे विद्यमानेन एकत्वत्वेन द्वित्वत्वेन वा अवच्छिद्यते पश्यन्तु एकत्वत्वावच्छिन्ना प्रकारता द्वित्वत्वावच्छिन्ना प्रकारता द्वित्वत्वावच्छिन्ना प्रकारता पश्यन्तु घटे विद्यमान प्रतियोगितायाः घटत्वेन अवच्छेदवत् घटाभावः इति यत्र उच्यते तत्र घटः प्रतियोगी घटे प्रतियोगिता तस्मिन्नेव घटे विद्यमानं घटत्वं प्रतियोगितायाः अवच्छेदकम् इति यथा उक्तं तद्वदेव अत्र एकत्वं कुत्र वर्तते घटे वर्तते तत्रैव प्रकारतापि अस्ति एकत्वेपि प्रकारता तर्हि एकत्वत्वं
किमस्ति प्रकारतायाः अवच्छेदकं भवति। सम्यक् ज्ञातं वा? तदेव अत्र उच्यते। घटे विद्यमान प्रतियोगितायाः घटत्वेन अवच्छेदवत् तथा च एकत्वत्वावच्छिन्न प्रकारता निरूपित घटादिनिष्ठ विशेषता निरूपक ज्ञान विशेषता निरूपकं यत् ज्ञानं तादृश ज्ञाननिष्ठ कार्यता निरूपित कारणताश्रय शब्द कारणता कुत्र भवति? शब्दे भवति। शब्देनैव किल तादृश ज्ञानम् उत्पद्यते इति कृत्वा कारणताश्रयत्वं शब्दे। तदेव अत्र उक्तं कार्यता निरूपित कारणताश्रय शब्द प्रयोग निष्ठ कार्यता निरूपित कारणताश्रयः संख्या। तादृश कार्यता निरूपित कारणताश्रयत्वं संख्यायाः लक्षणम्। इत्थमेव च तत्र तत्र योग्यं प्रकारं प्रकारतावच्छेदकं च प्रवेश्य व्यवहारपदघटितानि लक्षणानि परिष्कर्तुं यदितव्यम्। परिकर्तुम् इति वर्तते, परिष्कर्तुम्। वयमपि तान् प्रकारान् तत्र तत्र दर्शयिष्यामः। अद्य अत्र समापयामः। विधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः।